श्री गोवर्धनाष्टक कृष्ण प्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्ण प्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं
कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव स प्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव स प्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्णप्रसादेन समस्तशैल
साम्राज्यमाप्नोति च वैरिणोऽपि। शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं। स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः। महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने। श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं। स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः। आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं। कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन्। नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं। वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः। यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं। यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः। कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं। विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि। यमेव सप्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि। शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं। स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः। महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं। यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने। श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं। स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः। आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं। कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन्। नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं। वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः। यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं। यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः। कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं। विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि। यमेव सप्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं। कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि।
शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रेव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रेव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव स प्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रेव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रेव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव स प्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात्
गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं
स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रेव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रेव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टं यत्रेव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टं स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टं कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टं वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टं यत्रेव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टं विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः स्त्री गोवर्धनो मे दिशतामभीष्टं कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टं स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं
सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः शयितं किमत्रे त्यूहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टम् यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रैव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः शयितं किमत्रे त्यूहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासुगन्धे गोवर्धनो मे दिशतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टम् यत्रैव गङ्गा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम् कृष्णप्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तिः
महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रेव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहाय त्रमहत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासु गन्धे गोवर्धनो मे दिशतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टम् यत्रेव गंगा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम् कृष्ण प्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तेः महेन्द्रवज्राहतिमप्यजानन् गोवर्धनो मे दिशतामभीष्टम् यत्रेव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहाय त्रमहत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासु गन्धे गोवर्धनो मे दिशतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टम् यत्रेव गंगा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौ स गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम् कृष्ण प्रसादेन समस्तशैल साम्राज्यमाप्नोति च वैरिणोऽपि शक्रस्य यः प्राप बलिं स साक्षात् गोवर्धनो मे दिशतामभीष्टम् स्वप्रेष्ठहस्ताम्बुजसौकुमार्यं सुखानुभूते रतिभूमिवृत्तेः महेन्द्रवज्राहतिमप्यजानन्
गोवर्धनो मे दिशतामभीष्टम् यत्रेव कृष्णो वृषभानुपुत्र्या दानं गृहीतुं कलहं वितेने श्रुतेः स्पृहा यत्र महत्यतः श्री गोवर्धनो मे दिशतामभीष्टम् स्नात्वा सरहस्वशु समीरहस्ति यत्रैव नीपादिपरागधूलिः आलोलयन् खेलति चारुसस्री गोवर्धनो मे दिशतामभीष्टम् कस्तूरिकाभिः शयितं किमत्रे त्योऽहं प्रभोः स्वस्य मुहुर्वितन्वन् नैसर्गिकस्वीयशिलासु गन्धे गोवर्धनो मे दिशतामभीष्टम् वंशप्रतिध्वन्यनुसारवर्त्मा दिद्रक्ष्यवो यत्र हरिं हरिण्यः यान्त्यो लभन्ते न हि विस्मितः स गोवर्धनो मे दिशतामभीष्टम् यत्रेव गंगा मनुना विराधाम् आरोह्य मध्ये नुनिमग्ननौकः कृष्णो हि राधा नुगलो बभौस गोवर्धनो मे दिशतामभीष्टम् विना भवेत् किं हरिदासवर्य पदाश्रयं भक्तिरतः श्रयामि यमेव सप्रेम निजेशयोः श्री गोवर्धनो मे दिशतामभीष्टम्